ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। बहुव्रीहिप्रकरणे वयं स्मः। बहुव्रीहिसमासप्रकरणे वयं स्मः। गतपाठे अस्माभिः यद्यद् पठितं तद् एकवारं स्मरामः। गतपाठे तत्र तेनेदमिति सरूपे इति सूत्रस्थः अवशिष्टः विचारः अस्माभिः कृतः। तस्य अवशिष्टानि उदाहरणानि दृष्टानि। विशिष्य बाहु बाहवी इति उदाहरणमादाय तत्र चर्चा कृता। ततः ओर्गुणः इति सूत्रं पठितम्। ओर्गुणः इति सूत्रं यद्यपि गतपाठे एव आरब्धमासीत्, परन्तु अत्र तत्सम्बद्धः विशिष्टः विचारः कृतः। तत्र गुणशब्दस्य वैयर्थ्यं प्रतिपाद्य व्यर्थेन सता गुणशब्देन तत्र काचित् परिभाषा ज्ञाप्यते इति सिद्धान्तः अस्माभिः पठितः। तेन संज्ञापूर्वको विधिरनित्यः इति तत्र परिभाषायाः अस्माभिः पठनं कृतम्। तस्याः परिभाषायाः फलं तु स्वायम्भुवः इत्यादिषु गुणः न भवति, अपि तु अचिष्णुधातुभ्रुवाङ् योर्यङ् इत्यनेन सूत्रेण उमङ्-आदेशः भवति इति। ततश्च बहुव्रीहिसमासविधायकम् अन्यत् सूत्रं पठितं तेन सहेति तुल्ययोगे इति। तत्रैव तस्य यानि उदाहरणानि दृष्टानि तेषु उदाहरणेषु यथा सपुत्रः इति उदाहरणे तत्र अस्माभिः सः इत्यस्य स्थाने स इति आदेशविधायकं सूत्रं पठितम् वोपसर्जनस्य इति। तत्र च तेन सहेति तुल्ययोगे इत्यत्र तुल्ययोगे इति वचनं प्रायिकं भवति। विभाषासपूर्वस्य इति निर्देशबलात् अतः विभाषा सपूर्वस्य इति सूत्रस्थं सपूर्वस्य इति पदं सिद्ध्यति। नाम तस्मिन् पदे बहुव्रीहिसमासः प्रकृतसूत्रेण सिद्ध्यति। अपि च सकर्मकः सलोमकः इत्यादि निरूपाणि अपि सिद्ध्यन्ति इति एतावान् विचारः कश्चन गतपाठे अस्माभिः कृतः। अधुना तावत् वयम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रे सूत्रं वर्तते। तत्र वोपसर्जनस्य इति सूत्रानन्तरमेव साक्षात् सूत्रं भवति प्रकृत्या शिषि इति। तत्र सूत्रे द्वे पदे स्तः। प्रकृत्या तृतीया विभक्तेः एकवचनं तद् भवति इति साक्षात् दृश्यते। आशिषि आशिषि इति आशिष इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति इति तु पदच्छेदः। इदानीं सूत्रार्थ परिज्ञानाय तत्र सूत्रस्य स्थलम् अष्टाध्याय्यां द्रष्टव्यम्। अपि च कस्य कस्य अनुवर्तनं कः च अधिकारः प्रकृते वर्तते तत्सर्वम् अस्माभिः विचारणीयम्। कथयति सहस्य सत्संज्ञायाम् इत्यतः सः इत्येतत् अनुवृत्तं प्रथमया विपरिणम्यते। सहस्य इति अनुवृत्तं नाम सहस्य सहसंज्ञायाम् इत्यतः सहस्य इति अनुवृत्तितया आयाति। तस्य प्रकृते प्रथमान्ततया विपरिणामः भवति। नाम सः इत्येव लभ्यते अथवा सः इति शब्दः इत्येव लभ्यते। वस्तुतः सः इति तु अव्ययम्, परन्तु तत्र तेन सहेति तुल्ययोगे इत्यादिषु अथवा अन्यत्र कदाचित् अव्ययानां प्रकृतिम् आदाय अपि तस्य निर्देशाः भवन्ति। भवतु। एवञ्च तत् प्रथमान्ततया अनुवर्तते। अग्रे
उच्यते। तदाह किमाह सह शब्द इति नाम प्रथमान्ततया यदा सह शब्दः प्रकृते अनुवर्तते अत एव सह शब्दः इति तत्र प्रथमान्ततया तस्य शब्दं योजयित्वा अर्थः उच्यते नाम सह इति इत्यर्थः। अग्रे कथयति प्रकृत्या इति सूत्रार्थः कः कृतः पश्यन्तु। सः शब्दः प्रकृत्या स्यात् आशिषि। आशिषि नाम आशीर्वादार्थे गम्यमाने सः इति शब्दस्य स्थाने स इति आदेशो न भवति। एवं खलु। सः प्रकृत्या तिष्ठति नाम प्रकृतिभावः तस्य भवति, तस्य स्थाने यत्किमपि परिवर्तनं न भवति। यः कोऽपि यं कमपि विकारं सः इति शब्दः न प्राप्नोति। तदेव अग्रे कथयति स्वभावेन स्थितः स्यादित्यर्थः इति। नाम सः शब्दः यथा तस्य स्वभावः वर्तते नाम यथा तस्य स्वकीयं रूपं वर्तते तस्मिन्नेव रूपे सः तिष्ठति, तस्य स्थाने स इति आदेशो न भवति इत्यर्थः। अग्रे कथयति सभावो नेति यावत् इति नाम सभावः नाम तस्य स्थाने स इति न भवति इति अर्थः इति। तत्र उदाह्रियते किं स्वस्तिराज्ञे सह पुत्राय इति। प्रकृते आशीर्वादार्थः अस्ति। आशीर्वाददानार्थे तत्र स्वस्ति इति अव्ययं प्रयुक्तं वर्तते। नमः स्वस्ति स्वाहा स्वधा इत्यादिषु यत् अस्माभिः बहुधा पठितं नाम बहुत्र पठितं तद्योगे चतुर्थी विभक्ति भवति इत्यपि तेनैव सूत्रेण अस्माकं कृते उक्तं वर्तते। केन नमः स्वस्ति स्वाहा स्वधा इति विभक्त्यर्थप्रकरणे अस्माभिः सापि व्यवस्था दृष्टा आसीत्। अतः प्रकृते स्वस्ति इति योगे राज्ञे इति चतुर्थी भवति इति। स्वस्तिराज्ञे सहपुत्राय इति। तर्हि तत्र सहपुत्राय इत्यत्र पुत्रेण सह सह पुत्रः इत्येव भवति। प्रकृते वोपसर्जनस्य इत्यनेन सह स्थाने स न भवति। कुतः? प्रकृत्याशिषि आशीर्वादाः अत्र गम्यमानः अस्ति। आशीर्वादार्थः आशीर्वादप्रसङ्गः प्रकृते गम्यमानः वर्तते। अतः कृत्वा एव प्रकृते तत्र चतुर्थी एव श्रूयते। तत्र सः इत्यस्य स्थाने स इति आदेशः न भवति इति। चतुर्थी तु प्रकारान्तरेण, चतुर्थी तु स्वस्ति योगे आगता इति उक्तमेव मया, परन्तु सः इति स्थानस्य स इति आदेशो न भवति इति। अतः तत्र वयम् एतादृश नाम तेन सहेति तुल्ययोगे इति समासप्रसङ्गे सः शब्दस्य स इति आदेशं कर्तुं यदा गच्छामः ततः पूर्वमेव मनसि इदम् आलोचनीयम् किम अत्र आशीर्वादार्थः तु नास्ति। यदि आशीर्वादः यदि अस्ति तर्हि सः इत्यस्य स्थाने स इति आदेशः न कर्तव्यः। सः प्रकृत्या एव तिष्ठति। यदि तु आशीर्वाद भिन्नार्थः वर्तते, यथा पुत्रेण सह सपुत्रः, नाम सामान्या काचित् आशीर्वाद भिन्ना विवक्षा वर्तते अथवा भिन्नः सन्दर्भः, आशीर्वाद भिन्नः सन्दर्भः यदि वर्तते तत्र तु सः इत्यस्य स्थाने स इति आदेशः वोपसर्जनस्य इत्यनेन कर्तव्य एव। एवं खलु। तदेव कथयति अग्रे। तेन सहेति समासे कृते कः कथयति? व्याख्याता कथयति। आशीर्योगान्न सभावः, आशीर्योगबलात् प्रकृते सभावः न भवति इत्यर्थः। एवं खलु। अग्रे अन्यदपि उदाहरणं दत्तं। किम्? सहामात्याय। प्राक्तनवाक्यस्य पदद्वयम् अत्रापि योजनीयम्। किं तद् पदद्वयम्? स्वस्तिराज्ञे स्वस्तिराज्ञे सहामात्याय इत्यत्र। नाम अमात्येन सह यः वर्तते राजा तस्मै राज्ञे स्वस्ति। तर्हि प्रकृते अपि अमात्येन सह इति विग्रहः भवति। तेन सहेति तुल्ययोगे इत्यनेन समासः। अन्या सर्वापि प्रक्रिया यथा पूर्वं सपुत्रः इत्यत्र अस्माभिः दृष्टा तद्वत् प्रकृतेपि भवति। अतः सहामात्य इति
इति तत्र शब्दः निर्मितः भवति। चतुर्थ्याः एकवचने सहामात्याय इति भवति, एवं खलु। प्रकृते अपि स्वस्ति प्रसङ्गः वर्तते, नाम आशीर्वादप्रसङ्गः वर्तते इति कृत्वा सः इति शब्दस्य स्थाने स इति आदेशो न भवति इत्यर्थः। एवं किल। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इमानि च उदाहरणानि प्रकृते दत्तानि। अग्रे किञ्चन वार्तिकं वर्तते। वार्तिकम् इत्थं वर्तते। कथम् इति चेत् अगो वत्स हरेष्विति वाच्यम्। नाम तत्र कथं विग्रहः कर्तव्यः वार्तिकस्य। अगो वत्सहलेषु इति एकं पदं वर्तते। सप्तमी विभक्तेः बहुवचनान्तं तत्पदं भवति। अग्रिमं पदम् इति इति अस्ति, तद् प्रथमान्तं भवति। वाच्यम् इति अपि पदं तत्र प्रथमान्तमेव भवति खलु। तर्हि तत्र विग्रहः कथं कर्तव्यः। गौश्च वत्सश्च हलञ्च। गौवत्सहलानि तेषु गौवत्सहलेषु, एवं खलु। न गोवत्सहलेषु अगोवत्सहलेषु इति। ततः वार्तिकस्य अर्थः कः भवति चेत् कथयति अग्रे व्याख्याता। गोवत्सहलेषु परतः सहस्य प्रकृतिभावः न इत्यर्थः इति। नाम तत्र सः इति शब्दात् परे यदा गोशब्दः भवति अथवा वत्स इति शब्दः भवति अथवा हल इति शब्दः भवति तदा सहस्य प्रकृतिभावः न भवति। स्यान्नाम तत्र आशीर्वादार्थोऽपि। अतः आशीर्वादार्थे सत्यपि तत्र एतेषु पदेषु परेषु, कस्मात् परेषु, सः इति शब्दात् परेषु सः इति प्रकृतिभावं न प्राप्नोति, नाम प्रकृत्या न तिष्ठति, अपितु तस्य स्थाने वोपसर्जनस्य इत्यनेन सूत्रेण सभावः भवति इत्यर्थः। एवं किल। उदाह्रियते किं। सगव इति। सगवे इति खलु उदाह्रियते। तर्हि तत्र कथम् अस्माभिः विग्रहः प्रदर्शनीयः। यथा अन्येषु यथा गत उदाहरणयोः विग्रहः प्रदर्शितः तद्वत् प्रकृते अपि उदाहरणं प्रदर्शनीयं, तावदेव, एवं किल। तर्हि तत्र यथा स्वस्तिराज्ञे सह पुत्राय, तर्हि प्रकृते अपि तद्वदेव। नाम इदमपि उदाहरणं तद् आशीर्वादवचनम् अत्र अपि योजनीयम् इत्यर्थः। तद् कथयति किम्। राज्ञे स्वस्ति इति शेषः। नाम सगवे राज्ञे स्वस्ति अथवा स्वस्ति राज्ञे सगवे इति तत्र लभ्यते इत्यर्थः, एवं किल। अतः सगवे इत्यस्य तत्र विग्रहः कथं प्रदर्शनीयः इति चेत् गोभिः सह इति। तर्हि अलौकिकविग्रहः भवति सह गोभिस्, तेन सह तुल्ययोगे इत्यनेन समासः भवति। प्रातिपदिकसंज्ञा सुबलुक्। ततः सह गो इति आयाति। सह गो इत्यवस्थायां तत्र वोपसर्जनस्य इत्यनेन सूत्रेण सह स्थाने स इति आदेशः भवति। तर्हि तत्र आशीर्वादार्थः प्रकृते गम्यमानः अस्ति इति कृत्वा प्रकृत्या शिशि इत्यनेन सूत्रेण प्रकृतिभावस्य प्राप्तिर्भवति। परन्तु अगोवत्सहलेष्विति वाच्यम् इति वार्तिकेन तस्य प्रकृतिभावस्यापि निषेधः क्रियते। अतः सभावः भवत्येव, नाम वोपसर्जनस्य इत्यनेन सभावः भवत्येव। अतः सभावात् परं तत्र सगो इति शब्दः सिद्धः भवति। तर्हि सगो इति शब्दात् इति शब्दस्य तत्र चतुर्थी विभक्तेः एकवचने सगवे इति प्रयोगः भवति। अत्र अन्यः समासान्तप्रत्ययः नास्ति कोऽपि, एवं खलु। अतः गोभिः सह अथवा गवा सह
सगौः इति प्रथमविभक्तेः एकवचने भवति, चतुर्थीविभक्तेः एकवचने सगवे। प्रधानः विचारः तु अत्रत्याः अयमेव वर्तते यत् सः इत्यस्य स्थाने स इति आदेशः भवत्येव। तत्र प्रकृत्या शिशि इति प्रकृतिभावः न प्रवर्तते वार्तिकबलात्। एवमेव अग्रिमम् उदाहरणं पश्यन्तु। सवत्साय इति, वत्सः नाम तद् गोवत्साः ये भवन्ति। तर्हि वत्सैः सह एवं रीत्या अत्र विग्रहः कर्तव्यः। अन्यानि सर्वाणि कार्याणि यथा सगवे इति गोभिः सह सगवे इति जातानि कृतानि अस्माभिः तद्वदत्रापि अत्रापि आशीर्वादः वर्तते। स्वस्तिराज्ञे सवत्साय एवं खलु। तर्हि तदेव तत्र अत्रापि सः इत्यस्य आदौ वोपसर्जनस्य इत्यनेन विधानम् आरभ्यते, परन्तु तस्य प्रकृतिभावः प्रकृत्या शिशि इत्यनेन प्राप्यते, परन्तु अगोवत्सहलेष्विति वाच्यमिति वार्तिकेन तत्र प्रकृतिभावः न भवति इति कृत्वा वोपसर्जनस्य इत्यनेन सूत्रेण तत्र सः भावः भवत्येव। एवं खलु। परन्तु एकः विषयः, तत्र वोपसर्जनस्य इत्यनेन अपि खलु विकल्पेन क्रियते, तदपि बुद्धौ स्थापनीयम्। अतः सगवे इति एकमेव रूपं न भवति, पक्षे सह गवे इत्यपि रूपं भविष्यति। एवं खलु। आम्, प्रकृतिभावद्वारा सः नाम प्रकृतिभावस्य यद् उदाहरणं वर्तते उपरि दृष्टं, तत्र सः पुत्राय इति एकमेव भवति, परन्तु वोपसर्जनस्य इत्यनेन विकल्पेन उक्तं खलु। अतः पक्षे सह गवे इत्यपि प्रयोगः भविष्यति। एवमेव सवत्साय इत्यपि रूपं भविष्यति, सहवत्साय इत्यपि रूपं भविष्यति। एवमेव अग्रे अस्ति हलशब्दे परतः किं रूपं सहलाय इति। अत्र अन्यः कश्चन यस्मै आशीर्वादः दीयमानः वर्तते सः अध्याहर्तव्यः। यथा कृषिकाय स्वस्ति, स्वस्ति कृषिकाय सहलाय नाम हलेन सह यः वर्तते। हलः नाम येन भूमौ कर्षणं क्रियते, भूमेः मृदुकरणाय कर्षणं यत् क्रियते। अतः प्रकृते अपि तत्र पश्यन्तु सः तादृशं तत् प्रकृतिभावनिषेधम् अत्र ज्ञापितवानेव कः ग्रन्थकारः स्वयमेव। सः किम् उक्तवान् उदाहरणं सह हल न सहलाय इति न उक्तवान्, सहलाय इत्येव उक्तवान् सः। तर्हि वोपसर्जनस्य इत्यस्य प्रवृत्तिः अत्र भवति, अतः तेन सभावः पाक्षिकः भवत्येव। अतः पक्षे वोपसर्जनस्य इत्यनेन अपि विकल्पेन यः सभावः उच्यते तस्य कः अर्थः नाम पक्षे सः भावः अपि तिष्ठति एव। अतः अत्र उदाहरणत्रयम् इतोपि भवति इत्यर्थः। अतः सह गवे, सह वत्साय, सह हलाय इति इमानि त्रीणि रूपाणि पुनरपि भवन्ति एव इत्यर्थः। अतः जागरूकाः भवन्तु अस्मिन् विषये। कदाचित् सगवे, सवत्साय, सहलाय इत्येव रूपं भवति इति नास्ति। अहमपि फुट्नोट् मध्ये लिखन् अस्मि, यतः कदाचित् अग्रिमपर्याये पश्येयं तर्हि मम स्मरणं यथा स्यात् तथा। सह गवे अपि च सह वत्साय, सह वत्साय अपि च सह हलाय, सह हलाय इत्यपि इतीमानि अपि भवन्ति। एवं खलु। समीचीनम्। तर्हि एवञ्च अस्माभिः प्रकृत्या शिशि इति सूत्रस्थः विचारः सर्वोऽपि एतावता पठितः। अधुना वयम् अग्रिमं सूत्रं प्रति गच्छामः। अग्रे इदानीं कानिचन तादृशानि सूत्राणि उच्यमानानि सन्ति यैः सूत्रैः समासान्तप्रत्ययाः बहुव्रीहौ विधीयन्ते। नाम बहुव्रीहौ समासान्तव्यवस्था विशेषेण अधुना वक्ष्यते। तदेव कथयति व्याख्याता किं कथयन्नस्ति पश्यन्तु। अथ बहुव्रीहौ
असाधारण समासान्तानाः। इदानीं बहुव्रीहौ ये असाधारणाः समासान्त प्रत्ययाः वर्तन्ते तान् प्रत्ययान् आह नाम तान् प्रत्ययान् कथयति कः ग्रन्थकारः इत्यर्थः। अस्तु तर्हि तत्र पश्यन्तु सूत्रमस्ति बहुव्रीहौ संख्येये डज बहुगणात् इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। बहुव्रीहौ इति सप्तमी विभक्तेः एकवचनं भवति। संख्येये इति सप्तमी विभक्तेः एकवचनं भवति। डच् इति प्रथमा विभक्तेः एकवचनं भवति। अबाहुगणात् बहु च गणश्च बहुगणं तस्मात् बहुगणात् न बहुगणात् अबहुगणात् इति। एवं खलु। तत्र सत्यं बहुश्च गणश्च अनयोः समाहारः एव स्वीक्रियते, अतः एव एकवचनं लभ्यते खलु। अतः एव बहुगणात् इति कथयामः। पुनः तत्र नयात् पुनः समासः भवति न बहुगणात् अबहुगणात् इति। एतावान् तु प्रकृते पदच्छेदः वर्तते। एवं खलु। समासान्ताः इत्यस्य अधिकारः वर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकं सर्वमपि अनुवर्तते। एवं किल। तत्र कथयति किम् संख्येये यो बहुव्रीहि इति सूत्रार्थः द्रष्टव्यः। किं कथयति संख्येये यः बहुव्रीहिः तस्मात् डच् स्यात्। संख्येयार्थे यः बहुव्रीहि नाम संख्येये गम्यमाने अथवा संख्येये यः बहुव्रीहिः विहितः वर्तते। संख्येये बहुव्रीहिः केन विधीयते तत्सूत्रमस्माभिः बहुव्रीहि समास प्रकरणे एव बहुव्रीहि समास विधायक सूत्रत्वेन एव पठितं वर्तते। तत्सूत्रम् संख्यया व्यया सन्नादूराधिक संख्या संख्येये इति। नाम संख्येये विद्यमाना या संख्या तया संख्यया अव्ययादयः समस्यन्ते इति तेन उच्यते। अतः संख्येय बहुव्रीहिः नाम संख्यया व्ययासन्नादूराधिक इत्यनेन विहितः समासः इत्यर्थः। अतः कथयति किम् तदेव कथयन् अस्ति व्याख्याता अग्रे संख्यया व्ययासन्ना इति विहितः इति शेषः। बहुव्रीहौ संख्येये नाम संख्येय बहुव्रीहिः कः नाम संख्यया व्ययासन्ना दूराधिक इति एकमेव सूत्रं संख्येय बहुव्रीहिः इति नाम्ना व्यवह्रियते। यतः संख्येये तत्र या संख्या भवति सा संख्या तया संख्यया अव्ययादीनां समासः भवति इति कृत्वा संख्येय बहुव्रीहिः सः वर्तते। अतः तत्सूत्रगतः विचारः यदि बुद्धौ स्फुटः वर्तते तर्हि अत्र अधुना तत्र डच् प्रत्यय विधायकस्य अस्य सूत्रस्य उदाहरणानाम् अवगमनाय क्लेश एव नास्ति। यद्यपि इदं सूत्रम् अस्माभिः संख्यया व्ययासन्नादूराधिक इति सूत्र पठनसमये तस्य च उदाहरणानां साधनसमये असकृत इदं सूत्रं तत्र स्मृतम् आसीत्। भवन्तः स्मरेयुः। नाम वक्ष्यमाणः डच् नाम अग्रे डच् वक्ष्यते तेन अत्र अस्य रूपस्य सिद्धिः भविष्यति। उपदशाः आसन्नविंशाः अधिकचत्वारिंशाः इत्यादयः प्रयोगाः डच् प्रत्ययद्वारा डजिति समासान्त प्रत्ययद्वारा सिद्ध्यन्ति स्म। तदा अस्माभिः सर्वमपि सूक्ष्मतया पठितं भवन्तः स्मरेयुः। अधुना तस्य स्थलमागतं वर्तते। नाम यत्र अस्माभिः तत्सूत्रं द्रष्टव्यं वर्तते इत्यर्थः भवतु। एवञ्च कथयति अग्रे तस्मादिति नाम संख्येये यो बहुव्रीहिः सूत्रार्थः द्रष्टव्यः। संख्येये यो बहुव्रीहिः तस्मात् डच् स्यात्। तस्मात् बहुव्रीहि समासान्तात् तत्र डच् इति प्रत्ययः भवति इत्यर्थः। एवं खलु। अतः उदाहरणं किं
कथयति अग्रे उपदशाः ततः पूर्वं किमपि कथयति व्याख्याता किं कथयति पश्यामः बहुव्रीहौ इति पञ्चम्यर्थे सप्तमी इति भावः तर्हि तस्मात् इति अर्थः कुतः स्वीकृतः बहुव्रीहौ पञ्चमी बहुव्रीहौ संख्येये संख्येये यो बहुव्रीहिः तस्मात् एतादृशः अर्थः कुतः स्वीकृतः इति चेत् सूत्रे एव बहुव्रीहौ इति या सप्तमी श्रूयमाणा वर्तते सा सप्तमी पञ्चम्यर्थे वर्तते कथं पञ्चम्यर्थे सप्तमी किं पञ्चम्यर्थे अपि भवति वा अस्माभिः तत्र विभक्त्यर्थप्रकरणे एतादृशं विधानं न किमपि पठितम् एतादृशं सूत्रं न किमपि पठितं यत्र सप्तम्यर्थे पञ्चम्याः विधानं कृतं भवति इति चेत् आगमिष्यति सा व्यवस्था वस्तुतः वेदे भवति व्यत्ययेन तद् भवति वयम् अग्रे एकं सूत्रं पठिष्यामः अग्रिमेषु प्रकरणेषु व्यत्ययो बहुलं तत्रापि व्यत्ययद्वारा तस्यापि योगविभागद्वारा व्यत्ययं कृत्वा व्यत्ययद्वारा वेदे बहुविधाः व्यवस्थाः क्रियन्ते तत्सर्वम् अग्रे स्पष्टीभविष्यति भवतु नाम अचिरेण अस्मिन् प्रकरणे अपि तद्विषये चर्चा करिष्यते अतः सप्तम्यर्थे नाम पञ्चम्यर्थे प्रकृते सप्तमी विहिता वर्तते अतः तस्याः सप्तम्याः आधारः वा अधिकरणं वा इत्यादिः अर्थः न अपि तु पञ्चम्याः यः अर्थः भवति स एव अत्र अर्थः ग्राह्यः इत्यर्थः एवं खलु तर्हि बहुव्रीहि समासस्थं यत् पदं तस्मात् पदात् अपि च संख्येय बहुव्रीहि समासस्थं यत् पदं न तु यस्य कस्यापि बहुव्रीहेः तत्र ग्रहणं कर्तव्यं संख्येय बहुव्रीहि नाम संख्यया व्ययासन्नादूराधिक इत्यादिना सूत्रेण विहितः इत्यनेन कृतः यः बहुव्रीहि समासः अथवा निष्पन्नः यः बहुव्रीहि समासशब्दः तादृश बहुव्रीहि समासशब्दात् तत्र डच् इति प्रत्ययः भवति इत्यर्थः एवं खलु अतः कथयति किं कथयति अग्रे डच् स्यात् इति ततः अग्रे किं कथयति समासान्तस्तद्धितश्चेति ज्ञेयम् नाम तद्धिताः इत्यस्मिन् अधिकारे अयं डच् वर्तते अतः तद्धितसंज्ञा अस्य वर्तते किञ्च समासान्ताः तद्धिताः इत्यस्मिन्नेव अवान्तर अधिकारः अवान्तराधिकारो भवति समासान्ताः इति अतः समासान्तोऽपि अयं डच् वर्तते इत्यर्थः एवं खलु तर्हि तत्र उदाहरति किम् उपदशाः इति उदाहरणम् अस्माभिः विस्तरेण तत्र संख्यया व्ययासन्नादूराधिक इति सूत्रपठनसमये साधितं परन्तु प्रकृते सूत्रप्रसङ्गवशात् इतोपि अस्माभिः तद् पुनः एकवारं चिन्त्यमानं वर्तते किं कथयति दशानां समीपे ये सन्ति इति विग्रहः एवं खलु ते उपदशाः भवन्ति तर्हि दश आम् उप संख्यया व्ययासन्नादूराधिक संख्याः संख्येये इत्यनेन बहुव्रीहि समासः दशन् उप इत्यवस्थायां सुबुलुकु दशन् उप नाम सुप आसीत् सुब्लुकः परं दशन् उप इति स्थितिः आयाता तर्हि तत्र उपशब्दस्य उप इति अव्ययम् अथवा प्रथमा निर्दिष्टत्वात् अव्ययासन्नादूराधिक संख्याः इति प्रथमान्तपदनिर्दिष्टत्वात् पूर्वनिपातः उपदशन् इति शब्दः सिद्धः भवति ततः अग्रे कथयति किं कर्तव्यमिति उपदशन् शब्दात् डच प्रत्ययः केन भवति अनेन एव केन बहुव्रीहौ संख्येये डज बहुगणात् इत्यनेन अतः उपदशन् शब्दात् डचि न स्तद्धिते इति टिलोपः नकारान्तस्य पदस्य लोपः भवति भसंज्ञकस्य कदा तद्धितसंज्ञके प्रत्यये परतः इति तस्य अर्थः अतः नस्तद्धिते इति सूत्राय यद्यदपेक्षितं तत्तत्सर्वमपि अत्र लभ्यमानं वर्तते इति कृत्वा दशन् इत्यत्र विद्यमानस्य अन् इति भागस्य लोपात् परम् उपदश इति प्रयोगः सिद्धः भवति अतः तस्मात् बहुवचने जसि सति पूर्वसवर्णदीर्घादिकं कृत्वा उपदशाः इति प्रयोगः सिद्धः भवति तस्य च कः अर्थः इति अस्माभिः पूर्वं दृष्टम् एव आसीत् 9 वा 11 वा तत्र उपदशाः उच्यन्ते इत्यर्थः एवं खलु एवञ्च एकम् उदाहरणं प्रदाय
अन्यत्र सर्वत्रापि संख्येय बहुव्रीहौ अस्य डचः प्रवृत्तिः अस्माभिः ज्ञातव्या सा च प्रवृत्तिः अस्माभिः संख्यया व्ययासन्नादोराधिक इति सूत्रपठनसमये विस्तरेण दृष्टा। अधुना अग्रे प्रत्युदाहरणं प्रविशति। तत्र दलपरिष्कारं कुर्वन् कथयति। किम् अबहुगणात् किम् इति दलपरिष्कारं न दलप्रयोजनं नाम सूत्रे अबहुगणात् इति दलप्रयोजनम् इति दलनिवेशः यदि न क्रियेत तर्हि कापत्तिः तर्हि किं भविष्यति इति चेत् बहुव्रीहौ संख्येये डच् एतावदेव सूत्रं भवति। एवं खलु। तथा चेत् तत्र उपबहवः उपगणाः एते प्रयोगाः सिद्धिं न गच्छेयुः नाम येषां सिद्धिर्न स्यात् इति। अतः तत्र कथयति। किं कथयति पश्यन्तु। उपबहवः उपगणाः एकैकस्य रूपसिद्धिं कथयति। अग्रे किं कथयति। बहूनां समीपे ये सन्ति ते के ते उपबहवः भवन्ति। तर्हि बहूनां समीपे ये सन्ति अथवा बहूनां समीपे ये इति तत्र लौकिकविग्रहः भवति। अलौकिकविग्रहस्तु उप बहु जस् इति भवति। इत्यवस्थायां तत्र समासः भवति। संख्याव्ययासन्नादूराधिक इत्यनेन समासः भवति। कुतः यतः संख्येय बहुव्रीहेः एव तत्र विषयः अस्ति इति कृत्वा। परन्तु संख्येय बहुव्रीहौ इत्यनेन तु तत्र सत्यं तेनैव अत्र समासः वक्तव्यः। कुतः यथा बहु इति शब्दस्य गण इति शब्दस्य च संख्या इति संज्ञा भवति। बहु इत्यपि संख्यावाचकः शब्दः वर्तते, अपि च गण इत्यपि कश्चन संख्यावाचकः एव शब्दः तत्र भवति। अतः तेनैव समासः वक्तव्यः। प्रातिपदिकसंज्ञा सुब्लुकु इति। संख्यात्वं कुतः भवति बहुगणवतु डति संख्या तदेव अग्रे कथयन् अस्ति। उभयोः आदौ विग्रहं प्रदर्शयति। किं बहूनां समीपे ये सन्ति इति विग्रहः कस्य उपबहवः इत्यस्य, अपि च बहूनां गणस्य समीपे ये सन्ति इति लौकिकविग्रहः कस्य उपगणाः इत्यस्य। तत्र कथयति अग्रे किं बहुगणवतु डति संख्या इति संख्यात्वात् संख्यया व्ययासन्नादूराधिक संख्याः संख्येये इति समासः नाम तेन समासो भवति इत्यर्थः। स च विषयः उक्तः एव। एवं खलु। अग्रे कथयति अबहुगणात् इति निषेधान्न डच्। तत्र उपबहवः उपगणाः इति बहुवचने उदाहृतम् उपरि। अतः एकवचने तु कः भविष्यति कः प्रयोगः भविष्यति न एकवचने तत्र प्रयोगः न भवत्येव। कुतः यतः बहुशब्दः नित्यबहुवचनान्तः गणशब्दः अपि तत्र प्रकृते बहुवचनान्तत्वेन एव प्रयुक्तः वर्तते। अस्तु तर्हि बहुत्वे एव तत्र प्रयोगः साधितः वर्तते उपबहवः इति। नाम अबहुगणात् इति निषेधः खलु कृतः सूत्रे। अतः डच् प्रत्ययः न भवति, अपि तु उपबहु इत्यस्मात् शब्दात् जस् प्रत्ययः परे भवति। तत्र जसि च इत्यनेन गुणः भवति। गुणे सति उपबहो अस् अवादेशः उपबहव अस् उपबहवस् सस्य ऋत्वे विसर्गे उपबहवः इति प्रयोगः सिद्धः भवति इत्यर्थः। एवमेव उपगणशब्दात् जसि उपगणाः इति शब्दः सिद्धः भवति इत्यर्थः। एवं खलु। तर्हि तत्र अग्रे कश्चन विचारः उच्यमानः वर्तते। आम् डच् तु न भवति नाम अस्माभिः उपबहवः उपगणाः इति प्रयोगद्वयं यद् साधितं तत्र डचः प्रवृत्तिस्तु न भवति। एवं खलु। इदानीं तत्र कश्चन विषयः उच्यमानः वर्तते। किं कथयति ननु उपगणाः इत्यत्र डचि सति असति च रूपसाम्यात् किं तन्निषेधेन इति। एवं खलु। गणस्य अपि निषेधः कृतः तत्र डजर्थं केन सूत्रे एव विद्यमानेन अबहुगणात् इति शब्देन। तर्हि यदि तत्र गणशब्दात् डच् न स्यात् अथवा गणशब्दात् डच् स्यादपि
तर्हि अपि उपगणाः इत्येव प्रयोगः लभ्यते। चिन्तयन्तु, उपगणशब्दात् डच् समासान्तः, डचि सति तत्र टेः इत्यनेन उपगण इत्यत्र विद्यमानस्य णकारोत्तरवर्ति अकारस्य लोपः उपगण इति अवशिष्यते। उपगण अ नाम एषः अ डचः अ इति लप्स्यते। तर्हि डचः अकारस्य योजनेन तत्र उपगण इत्यस्य च अकारस्य लोपेन टेः वा अथवा यस्य च इत्यनेन तस्य अकारस्य लोपः भवितुमर्हति। लोपेन पुनरपि मूलप्रातिपदिकं तत्र उपगण इत्येव लभ्यते खलु। पुनः उपगण इति अकारान्तात् पुनः जस् इति प्रत्ययः कृतः यदि, तर्हि जसि सति उपगणाः इति प्रयोगः, तथापि उपगणाः इत्येव खलु लभ्यते। अतः तदेव कथयति, ननु उपगणा इत्यत्र डचि सति असति च डच् प्रत्ययं कुर्मः अथवा न कुर्मः, तथापि रूपसाम्यात् किं तन्निषेधेन, नाम रूपं तु समानमेव भवति। डचि सति अपि उपगणाः इति सिद्ध्यति बहुवचने, अपि च डचः अभावे सत्यपि उपगणाः इत्येव खलु प्रयोगः सिद्ध्यति। अतः प्रकृते किं प्रयोजनं नाम डच् तत्र सूत्रे गण शब्दात् गणान्तात् बहुव्रीहेः तत्र डच् प्रत्ययो न भवति इति निषेधस्य किं प्रयोजनम् इत्यत आह। एतादृश शङ्कायां गम्यमानायां भोः अबहुगणात् इत्यत्र गणशब्दविषयकः यः निषेधः उक्तः वर्तते सः निषेधः अतीव विचिन्त्य उक्तः वर्तते। अतः तस्य वैयर्थ्यं तु न मन्तव्यं, तत्र अस्ति किञ्चन प्रयोजनं। तत् किं प्रयोजनमस्ति तद्विषये आह। किम् आह, किं कथयन्नस्ति चेत् तद्द्रष्टव्यम्। अत्र स्वरे विशेषः इति कथयति, नाम अत्र स्वरे विशेषः अस्ति इत्यर्थः। कथं स्वरे विशेषः भवति चेत् कथयति, डचि सति चितः इति अन्तोदात्तत्वं स्यादित्यर्थः। चितः इति सूत्रमेव खलु वर्तते एकं, तेन सूत्रेण अन्तोदात्तत्वं विधीयते। परन्तु अन्तोदात्तत्वं बहुगणाः इति शब्दस्य नापेक्षितं, तच्च विधीयमानम् आसीत् केन, चितः इत्यनेन। यदि अत्र डच् कृतः तर्हि प्रकृते अस्य अपि चिदन्तत्वं सम्पत्स्यते। कस्य, उपगण इति शब्दस्य चिदन्तत्वे सति तत्र नाम बहुत्वं नापेक्षितं, बहुत्वं क्षन्तव्यः, अन्तोदात्तत्वं नापेक्षितम्। अतः तदन्तोदात्तत्वं यदि नापेक्षितम् अथवा तस्य प्रवृत्तिः यथा न स्यात् तर्हि गणशब्दात् चित् इति समासान्तः प्रत्ययः एव न विधातव्यः। स च समासान्तः चित् इति प्रत्ययः कः, डच् इति। अतः डचश्चित्वात् प्रकृते अन्तोदात्तत्वं समस्तपदस्य प्राप्नोति स्म, तद् अन्तोदात्तत्वं तु नापेक्षितम्। अतः एव प्रकृते गणान्तात् बहुव्रीहेः, गणान्तात् संख्येय बहुव्रीहेः तत्र डच् प्रत्ययस्य निषेधः सूत्रे विद्यमानेन अबहुगणात् इत्यनेन एव सूत्रेण उच्यते इत्यर्थः। समीचीनम्। किञ्च उपबहवः इत्यत्र यदि समासान्तः डच् प्रत्ययः स्यात् तर्हि कापत्तिः तदपि द्रष्टव्यं खलु। चिन्तयन्तु, उपबहु इति शब्दात् डच् इति प्रत्ययः विहितः यदि, तर्हि डचि सति डचि परतः उपबहु तत्र टेः लोपः यदि स्यात्, उपबहु इत्यत्र विद्यमानस्य अकारस्य यदि लोपः स्यात् तर्हि तु तत्र उपबह इति प्रयोगः स्यात्। उपबह इति अवस्थायाम् उपबहः इत्येव प्रयोगः स्यात्, तस्य उपबहवः इति न स्यात्। उपबहवः तु बहुवचनत्वे उपबहु इति शब्दस्य लभ्यते, तस्य उकारस्य ओ इति जसि च इत्यनेन गुणे सति खलु। यदि तत्र डच् क्रियते तर्हि ओर् गुणः किं प्राप्नोति स्म, तेन किमुच्यते, ओवर्णान्तस्य भस्य गुणः स्यात् तद्धिते एवं खलु। तर्हि ओर् गुणः उवर्णान्तस्य भस्य, तर्हि प्रकृते ओवर्णान्तत्वम् अस्ति एव खलु। कस्य, उपबहु इत्यस्य उवर्णान्तत्वम् अस्ति एव। पुनः डच् प्रत्ययः यदि कृतः तर्हि भसौन्यापि अस्ति एव। तथा चेत् गुणः स्यात् तद्धिते, नाम तस्य गुणः भविष्यति कदा, तद्धित प्रत्यये परतः। एवञ्च डच् इति विहितः सः तद्धित प्रत्ययः एव भवति। यदि गुणः कृतः तर्हि का स्थितिः भविष्यति, उपबहो पुनः अवादेशः,
बहु अवादेशे सति उपबहो उपबह अव उपबहव पुनः उपबहव इत्यस्मात् शब्दात् जस् प्रत्ययः भवति। जस् प्रत्यये सति उपबहवाः इति अनिष्टः प्रयोगः भवति। तद् यथा न स्यात्। अतः बहु इति शब्दान्तात् बहुव्रीहेः तत्र समासान्तस्य डचः निषेधः उक्तः। अन्यथा उपबहवाः इति प्रयोगः भवति स्म। परन्तु बहुवचने प्रयोगः कः अपेक्षितः? उपबहवः इत्येव प्रयोगः प्रकृते अपेक्षितः वर्तते। अतः तादृशम् अनिष्टं यथा न प्रसूयेत तदर्थं प्रकृते बहुशब्दान्तात् गणशब्दान्तात् च समासान्तस्य डचो निषेधः वक्तव्यः इत्यर्थः। अयं विचारः उपबहु इति विषये मूले व्याख्यात्रा न चर्चितं वर्तते, न च मूले चर्चितं वर्तते। अयं विचारः मम बुद्धौ आगतः इति कृत्वा मया भवतां सौकर्यार्थम् अत्र एषः विचारः उपस्थापितः। कुतः? यथा उपगणाः इति शब्दम् आदाय एव विशिष्य चर्चा कृता खलु केन? व्याख्याता। तर्हि तेन कुतः उपबहु इति शब्द विषयमादाय चर्चा न कृता? नाम तत्र तादृशः कश्चन विशेषः एव नास्ति, अतः सः न कृतवान्। परन्तु तथापि अस्माभिः तु तत्र आन्तं सूक्ष्मतया विचिन्त्य तत्रापि द्रष्टव्यं यत् अच डच प्रत्ययस्य निषेधस्य वस्तुतः प्रयोजनं किं का अनिष्टता तत्र जायते। अतः तस्याः अनिष्टतायाः रक्षणाय एव तत्र डच प्रत्ययस्य अभावः अत्र ऋषिणा उक्तः। अतः तस्य प्रयोजनम् अस्माभिः सम्यक्तया एवं रीत्या एकैकस्य विषयस्य अवगमनात् परम् अवगन्तव्यम् इत्यर्थः। एवं खलु? एवं तर्हि एतावान् विषयः अस्मिन् सूत्रे, नाम अस्य सूत्रस्य इमानि उदाहरणानि अस्माभिः दृष्टानि। अधुना एतत् सूत्र संबद्धं किञ्चन वार्तिकम् अग्रे अस्माभिः पठ्यमानं वर्तते। वार्तिकं कथं भवति इति चेत् तत्र संख्यायास्तत्पुरुषस्य वाच्यः इति वार्तिकं भवति। संख्यायाः इति तत्र षष्ठी विभक्तेः एकवचनं भवति। तत्पुरुषस्य इत्यपि षष्ठी विभक्तेः एकवचनं भवति। वाच्यः इत्यपि षष्ठी विभक्ते इति प्रथमा विभक्तेः विधीयमानं प्रथमान्तं पदं भवति इति। कोऽर्थः वार्तिकस्य इति चेत् कथयति अग्रे संख्याया इति, नाम संख्यान्तस्तत्पुरुषस्य संख्यान्ततत्पुरुषस्य नाम तादृशः तत्पुरुषः यः संख्यान्तः भवति। संख्यायास्तत्पुरुषस्य वाच्यः इति उक्तं। तत्र बहुव्रीहौ इदानीं तत्पुरुष चर्चा प्रकृते क्रियमाणा वर्तते इत्यर्थः। कुतः? यतः डचः प्रसङ्गः आरब्धः वर्तते। डचः प्रसङ्गः आरब्धः वर्तते इति कृत्वा तत्र प्रत्ययः प्रकृते अस्ति इति कृत्वा तत्पुरुषमादाय डचः कञ्चन विचारम् अत्रैव वदन् अस्ति ग्रन्थकारः। संख्यान्त तत्पुरुषस्य समासान्तः डच वक्तव्यः इत्यर्थः इति अर्थः वर्तते। कस्य? संख्यायास्तत्पुरुषस्य इत्यस्य। एवं खलु? तर्हि तत्र अधुना उदाहरणम् अग्रे द्रष्टव्यं वर्तते। तत्र भाष्ये इदं वार्तिकम् इत्थं पठनाय लभ्यते। कथं? डच् प्रकरणे संख्यायास्तत्पुरुषस्योपसंख्यानं निस्त्रिंशद्यार्थम्। तत्र भाष्यकारः कथयति डच् प्रकरणे तत्पुरुषस्योपसंख्यानं कर्तव्यम्। किं प्रयोजनं? निस्त्रिंशाद्यर्थम्। निस्त्रिंशानि वर्षाणि निश्चत्वारिंशानि वर्षाणि। कुतः अहं भाष्यम् उद्घाट्य भाष्यस्थम् अपि विचारं प्रकृते
आरब्धवान् अस्मि इति चेत् अत्र अग्रे व्याख्यागतः कश्चन विचारः वर्तते। तस्य व्याख्यागतस्य विचारस्य अवगमनाय तत्र प्रकृतसूत्रस्थस्य भाष्यस्य एकवारं दृष्टिपातः अपेक्षितः, नाम तस्य भाष्यस्य उपरि दृष्टिपातः अपेक्षितः वर्तते। भवतु, चिन्ता नास्ति, अतीव सरलः विषयः अस्ति, अवगम्स्यते। परन्तु सद्यः व्याख्याता यथा नयन् अस्ति ततः वयं गच्छामः। किं कथितवान् सः? वार्तिकेन किम् उच्यते? वार्तिकस्य अर्थः कः उक्तः? नाम संख्यान्तस्तत्पुरुषः समासान्तः संख्यान्त तत्पुरुषस्य समासान्तः डच् प्रत्ययः वक्तव्यः इत्यर्थः। एवं खलु? तर्हि तत्रोच्यते, अग्रे कथ्यते। किं कथ्यते इति चेत् अस्तु, अस्य वार्तिकस्य उदाहरणात् पूर्वं नाम यत् सूत्रं वर्तते, बहुव्रीहौ संख्येये डजबहुगणात्, तत्र संख्यावाचकस्य संख्यान्ततया डजन्तस्य उदाहरणं भवन्तः पठितवन्तः सन्ति इति अहं चिन्तयेम। द्वौ वा त्रयो वा द्वित्राः, तत्रापि डज एव प्रत्ययः वर्तते खलु? अतः तद् अपि बुद्धौ स्थापनीयम्। द्विरावृत्ताः दश, द्विदशाः विंशतिरित्यर्थः। अत्र द्वौ वा त्रयो वा द्वित्राः इति यद् उच्यते खलु, तत्रापि डज वर्तते। अतः संख्यान्तस्य नाम संख्यावाचकस्य संख्यावाचकेन सह डचः उदाहरणमपि सम्भवति। नाम संख्येयसमासः यः अस्माभिः तावता पूर्वं पठितः, तस्य यानि उदाहरणानि अस्माभिः पठितानि संख्याव्यय इत्यत्र, तानि सर्वाणि अपि उदाहरणानि बहुव्रीहौ संख्येये डजबहुगणात् इत्यस्य सूत्रस्यापि भवन्ति। प्रकृते तु उपदशाः इति केवलमेकमेव उदाहरणं दत्तम्, अपि च प्रत्युदाहरणत्वेन तत्र उदाहरणद्वयं चर्चितम्, उपबहवः उपगणाः इति। इदानीम् अत्र मध्ये वस्तुतः तत्पुरुषस्य सम्बद्धं वार्तिकम् आरब्धं वर्तते। कुतः? नाम डचः प्रसङ्गः प्रचलन् वर्तते, अतः कृत्वा। तर्हि अयं सर्वोऽपि विषयः कुतः तत्र न व्याख्यातः? नाम तत्पुरुषप्रकरणे एव कुतः न व्याख्यातः इति चेत्, प्रकृते केनचन अध्येत्रा डचः समग्रापि पृष्ठभूमिः अधीता भवति, पृष्ठभूमिः दृष्टा भवति। बहुव्रीहौ संख्येये डज बहुगणात् इत्यनेन डच् प्रत्ययः कृतः। तस्य उदाहरणं प्रत्युदाहरणं सर्वं सूक्ष्मतया विचिन्त्य सः संख्यया व्ययासन्नादोराधिक इत्यादि उदाहरणं मनसि कृत्य सम्यक् आलोडितवान् भवति। अतः डचः सर्वोऽपि विचारः सर्वापि स्थितिः तस्य बुद्धौ भवति। अतः प्रकृते अधुना आगत्य तत्र तत्पुरुषे तत्र डच प्रत्ययस्य नियमं कथयन् अस्ति। किं? संख्यायास्तत्पुरुषस्य वाच्यः, अर्थात् संख्यान्त तत्पुरुषस्य, नाम तादृशः तत्पुरुषः यस्य तत्पुरुषस्य अन्ते अथवा उत्तरपदं वा संख्यावाचकं भवति। अतः तादृशसंख्यान्त तत्पुरुषस्य समासान्तः डच् इति प्रत्ययः वक्तव्यः इति वार्तिकस्य अर्थः भवति। अस्तु, उदाहरणानां तु सिद्धिः अग्रे करिष्यते। उदाहरणं वर्तते, किं मूले उच्यते, किमुच्यते? निर्गतानि 30 निस्त्रिंशानि वर्षाणि चैत्रस्य। चैत्रस्य निस्त्रिंशानि वर्षाणि निर्गतानि इत्यर्थः। तर्हि तत्र इति तु लौकिकविग्रहः वर्तते। किं? निर्गतानि 30 निस्त्रिंशानि, तर्हि निर्गतानि 30 इति लौकिकविग्रहः। अलौकिकविग्रहः कथम् इति चेत्, निर्गत जस् 30 ङस् 30 ङसि इति 30 इति पञ्चम्यन्तं तत्र वर्तते। अतः अलौकिकविग्रहोऽपि कृतः। अलौकिकविग्रहवेलायां समासः वक्तव्यः, तत्पुरुषसमासः वक्तव्यः। केन समासः वक्तव्यः इति चेत् तत्र कथयति व्याख्याता अग्रे। किं कथयति?
निरादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन सूत्रेण क्षन्तव्यः इत्यनेन वार्तिकेन तत्र समासः भवति। अतः निरादयः क्रान्ताद्यर्थे पञ्चम्या प्रकृते समासः भवति, स च तत्पुरुषसमासः भवति। किं लभ्यते? तत्र निर्गत इति लौकिकविग्रहेण स्वीक्रियते क्षन्तव्यः, परन्तु निर्गतार्थद्योतकः निर इति शब्दः प्रादिशब्दः तत्र गृह्यते। अतः निर इत्यस्मात् तत्र अलौकिकविग्रहे निर 30 ङस् इत्येव स्वीक्रियते। तर्हि प्रातिपदिकसंज्ञा समासः निरादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन समासः, प्रातिपदिकसंज्ञा सुब्लुक् निर 30 इति अवशिष्यते। निर 30 इत्यवस्थायां तत्र सन्धिकार्यमपि भवति, रेफस्य विसर्गः भवति, अपि च तत्र विसर्गस्य सकारः भवति, निस्त्रिंशत् इति आयाति। तत्सर्वम् अस्माभिः सन्धिप्रकरणे विस्तरेण पठितम्। निस्त्रिंशत् इत्यवस्थायां तत्र कथयति अग्रे डच्। केन डच् इति चेत् संख्यायास्तत्पुरुषस्य वाच्यः इत्यनेन वार्तिकेन डच् इति प्रत्ययः भवति। का स्थितिः जाता? निस्त्रिंशत् डच्, डचः अ अवशिष्यते, निस्त्रिंशत् अ, एवं खलु? अतः तत्र निस्त्रिंशत् अ इत्यवस्थायाम् अग्रे कथयति टेः इति टिलोपः। निस्त्रिंशत् इत्यत्र यः अन्ते टिभागः वर्तमानः वर्तते अचोन्त्यादि इत्यनेन, अत् इति यः टिभागः वर्तते तस्य लोपः भवति। तर्हि किमवशिष्यते? निस्त्रिंश अ, निस्त्रिंश इति। निस्त्रिंश शब्दात् जस् प्रत्ययः भवति, तस्य स्थाने शी भवति, नुमागमः भवति। निस्त्रिंशानि इति नाम यथा फलं फले फलानि, फलानि इति अस्माभिः प्रयोगः शब्दाधिकारे साधितः, तद्वद् प्रकृते अपि निस्त्रिंशानि इति सिद्ध्यति। कुतः? यथा वर्षाणि इति विशेषणपदं तत्र नपुंसकलिङ्गे वर्तते इति कृत्वा। कः अर्थः? 30 अधिकानि इति यावत्, नाम चैत्रस्य निस्त्रिंशानि वर्षाणि निर्गतानि 30, नाम चैत्रस्य निस्त्रिंशानि वर्षाणि सम्पन्नानि इति यदि कथयामः, यदि 30 अधिकानि वर्षाणि जातानि सन्ति अस्य कस्य? चैत्रस्य, नाम अस्य वयः तावत् जातः, तावत् जातं वर्तते इत्यर्थः। एवं खलु? अग्रे कथ्यते किम्? निर्गतः 30 अङ्गुलिभ्यः निस्त्रिंशः खड्गः इत्यर्थः। अन्यद उदाहरणं ददाति। कस्य? संख्यायास्तत्पुरुषस्य वाच्यः। तर्हि अत्र गत उदाहरणे यथा अस्माभिः तादृशं तत्पुरुषं वयं दृष्टवन्तः यस्य अन्ते संख्याशब्दः वर्तते, अतः तस्मात् अस्माभिः डच् प्रत्ययः कृतः। इदानीं तादृशस्य एव तत्पुरुषस्य अस्माभिः एकम् अन्यद् उदाहरणम् अवलोक्यमानं वर्तते। संख्यान्तः सः तत्पुरुषः, अतः तस्मात् डच् प्रत्ययः अग्रे भविष्यति। किं कथयति? निस्त्रिंशः खड्गः इति साधनीयं। तत्र कथयति किं कथयति? समासादिपूर्ववत्, नाम समासादिकम् अत्र सर्वमपि पूर्ववत् कर्तव्यं। पूर्ववत् नाम निस्त्रिंशानि इत्यत्र यथा कृतं तद्वत्। तर्हि कथं विग्रहः? निर्गतः हस्तात् निस्त्रिंशः खड्गः, निर्गतः 30 निस्त्रिंशः खड्गः, एवं रीत्या न कृतमेव खलु। मूले एव विग्रहः कृतः वर्तते। कथं? निर्गतः 30 अङ्गुल्येभ्यः इति। 30 अङ्गुल्येभ्यः अपि निर्गच्छति यः, कः? खड्गः, तादृशः खड्गः, नाम तस्य दैर्घ्यं वा वैशाल्यं वा 30 अङ्गुलीनां यथा दैर्घ्यम् अथवा वैशाल्यं भवति ततोपि अधिकं भवति। नाम 30 अङ्गुलिषु अपि सः खड्गः तत्र गृहीतुं नायाति इत्यर्थः। अतः तस्य परिमाणं तावद् वर्तते इत्यर्थः। एवं खलु? अतः तद् निर्गतः 30 इति अलौकिकविग्रहः, क्षन्तव्यः लौकिकविग्रहः, अलौकिकविग्रहः निर 30 ङसि इति। समासः केन? तदेव निरादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन समासः प्रातिसंज्ञा सुब्लुक् निर
निस्त्रिंशत् इति आयाति। अत्रापि डच् प्रत्ययः केन वार्तिकेन संख्यायास्तत्पुरुषस्य वाच्यः इत्यनेन वार्तिकेन प्रत्ययः भवति। स च प्रत्ययः कः? डच् प्रत्ययः। यथा पूर्वं निस्त्रिंश इति शब्दः निर्मितः तद्वत् अत्रापि निस्त्रिंश इति शब्दः एव निर्मीयते। खड्ग इति शब्दस्य विशेषणरूपः सः शब्दः भवति इति कृत्वा तत्र निस्त्रिंशः इति प्रयोगः सिद्धः भवति इत्यर्थः। तत्पुरुषसमासः प्रकृते वर्तते, संख्यान्तश्च वर्तते, अतः डच् इति समासान्तः प्रत्ययः तत्पुरुषेऽपि एतादृशस्थले भवति इत्यर्थः। एवं खलु? किं कथय व्याख्याता? 30 अधिकाङ्गुलिः इत्यर्थः। नाम अयं खड्गः 30 अधिकाङ्गुलिः वर्तते इति खलु? नाम 30 अङ्गुल्यः यावत् परिमाणं भवति ततोपि अतिक्राम्य अस्य परिमाणं वर्तते खड्गस्य इत्यर्थः खलु? तर्हि एतावान् विचारः वार्तिकम् आदाय ग्रन्थकारेण कृतः वर्तते। इदानीम् अत्र अन्योपि कश्चन विचारः क्रियमाणः वर्तते। सः विचारः अस्माभिः अवधानेन श्रोतव्यः। किं कथयति? तर्हि सूत्रस्य अर्थः वार्तिकं च एतत् सर्वमपि अस्माभिः सम्यक् बुद्धौ स्थापनीयम्। पठितं विचारं सम्यक्तया मनसि दृढीकृत्य अग्रे व्याख्यात्रा उच्यमानः विचारः अवगन्तुं शक्यते। भवतु कथयति, न च गवां 20 गोविंशतिः इत्यत्र अतिप्रसङ्गः शङ्क्यः। न वा गवां 20 प्रकृते गोविंशतिः इति सिद्ध्यति। कः लौकिकविग्रहः? गवां 20 इति लौकिकविग्रहः। समासः भवति, समासद्वारा गोविंशतिः इति शब्दः सिद्धः भवति। गोविंशति इति प्रकृतेऽपि तत्पुरुषसमासः एव वर्तते। अपि च तत्पुरुषसमासः अपि तादृशः वर्तते यस्य अन्ते संख्यावाचकः शब्दः वर्तते 20 इति। अतः संख्यायास्तत्पुरुषस्य वाच्यः इत्यनेन प्रकृते डच् प्रत्ययः स्यात्। डच् प्रत्ययः यदि स्यात् तर्हि गोविंशति ड। तथा चेत् अस्माभिः तत्र डचि सति ति इत्यस्य लोपः एव क्रियेत। ति विंशतेर्डिति उक्तं खलु तेन। अतः तस्य लोपानन्तरं गोविंशः, गोविंश इति शब्दात् पुनः डचि सति तत्र पररूपे सति गोविंशः इति प्रयोगः सिद्धः स्यात्। परन्तु गोविंशति इति प्रयोगस्तु नापेक्षितः। प्रयोगः कः अपेक्षितः? गोविंशतिः इत्येव अपेक्षितः। तर्हि कथम् अत्र तिलोपः वार्येत? चेत् तिलोपः वारणीयः यदि तर्हि डच् न कर्तव्यः। यदि प्रकृते परन्तु प्रकृते डच् कुतः न भवेत्? यतः डचः प्राप्तिः जायमाना वर्तते खलु। केन? संख्यायास्तत्पुरुषस्य वाच्यः इत्यनेन डचः प्राप्तिः जायमाना वर्तते खलु। अतः तत्र तथापि प्राप्तिः जायमाना अस्ति, तथापि भवान् कथयन् अस्ति न च। नाम एवं रीत्या आरम्भः कृतः वर्तते। न च गवां 20 गोविंशति इत्यत्र अतिप्रसङ्गः शङ्क्यः। कस्य अतिप्रसङ्गः? प्रकृतवार्तिकस्य। संख्यायास्तत्पुरुषस्य वाच्यः इत्यस्य वार्तिकस्य न शङ्क्यः। कुतः न शङ्क्यः? तं विषयं कथयति। किम्? अव्ययादेः इति विशेषणादिति भाष्ये स्पष्टम्। भाष्ये तत्र अव्ययादेः इत्युक्तम्। नाम संख्यायास्तत्पुरुषस्य वाच्यम् इति यद् विधानं वर्तते तद् विधानं तादृशस्य एव तत्पुरुषस्य नाम इति यद् डचः विधानं वर्तते तत्र सः डच् तादृशात् एव संख्यान्तात् तत्पुरुषात् भविष्यति यस्य संख्यान्तस्य तत्पुरुषस्य पूर्वपदं नाम आदिपदम् अव्ययभूतं भविष्यति नान्यत्र। कुतः? तत्र भाष्ये एव उक्तं वर्तते। किम्? तत्र एवं रीत्या उच्यते। अहं तत्र कथयामि।
अव्ययादेरिति च वक्तव्यम् इति भाष्यस्य वचनं वर्तते। उपसंख्यानभाष्ये बहुव्रीहौ संख्येये डज बहुगणात् इत्यत्र भाष्ये एव तत्र उच्यते। यदि भवन्तः भाष्यम् उद्घाट्य पश्यन्ति तर्हि तत्र ज्ञायते किम् अव्ययादेरिति च वक्तव्यम् इह माभूत् क्व माभूत् गोत्रिंशत् गोचत्वारिंशत् इति प्रकृते एतेन गोविंशति इति स्वीकृतम्। अयमेव भेदः तावदेव। अतः भाष्ये एतस्य वार्तिकस्य सन्दर्भे उक्तम् अस्ति। कस्य वार्तिकस्य सन्दर्भे? संख्यायास्तत्पुरुषस्य वाच्यः इत्यस्य वार्तिकस्य सन्दर्भे उक्तं वर्तते। नाम संख्यान्तः तत्पुरुषः अपेक्षितः सत्यं, तस्मादेव तत्र इदं भवति किम्, तस्मादेव तत्र समासान्तः डच् इति प्रत्ययः कर्तव्यः सत्यं, परन्तु सः संख्यान्तः तत्पुरुषः कीदृशः अपेक्षितः इति चेत् यस्य पूर्वपदम् अव्ययं भवेत्। नाम सः संख्यान्तः तत्पुरुषः अव्ययादिः स्यात्। यथा अस्माभिः उपरि उदाहरणद्वयं निर्मितं। निस्त्रिंशानि, तत्र निर् इति अव्ययम् अस्ति पूर्वपदम्। एवमेव निस्त्रिंशः, तत्रापि निर् इति अव्ययं वर्तते पूर्वपदम्, अतः तत्र डच् भवति। गोविंशतिः, गवांविंशतिः, गोविंशतिः इत्यत्र तु संख्यान्तः सः तत्पुरुषः इति सत्यं, परन्तु गोशब्दः तत्र पूर्वं नास्ति। अतः गोविंशतिः इत्यत्र समासान्तः डच् प्रत्ययः न शङ्कनीयः इति कश्चन विचारः। अन्यः अपि अत्र कश्चन विचारः अस्ति, परन्तु तं विचारं वयम् अग्रिमपाठे पठिष्यामः। तावता भवन्तः एतावत् पर्यन्तं पठितः यः विचारः तं विचारं सम्यक् बुद्धौ स्थापयन्तु, सर्वान् विषयान् बुद्धौ कुर्वन्तु। अग्रिमः विचारः अपि प्रकृते अचिरेण अस्माभिः अग्रिमपाठे विचारयिष्यते। अतः सद्यः वयम् अत्रैव मङ्गलं कुर्मः। मङ्गलं च विधाय अस्य पाठस्य अद्य अत्रैव उपसंहारं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।